આવ્યો રે આવ્યો આવ્યો રે આવ્યો આવ્યો રે મહોત્સવ આજ અમારે આંગણે ઓમ હરે કૃષ્ણ મહારાજ કી જય सहस्रशैरिका पुरुषः सहस्राक्ष सहस्रपात सभमिक्तो सर्वदद्वृतवाद्यादिदन्तसाङ्कुलम् पुरुष एवेदग्गो सर्वं दद्भूतं दत्तभाव्यम् भूतामृतवस्येधानो सदन्नेन तिरोहति एतावानस्य महिमातो ध्यायां स पुरुषः पादस्य विधवा भूतानि त्रिपादस्यामृतं दिभिः त्रिपादोद्व उदयत् पुरुषः पादोषे भवत् पुनः ततो विक्रमं व्यक्रामत्स सदानसने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिज्यदवसाद् भूमिमधो पुरः तस्माज्जज्ञात् सर्वभूतः साम्प्रतं प्रकदाद्यम् वसुस्तां सगरे वायव्य नारायण्य ग्राम्यं सजे तस्माज्जज्ञात् सर्वभूतरिचः सामानि जग्निरे छन्दग्निः जग्निरे तस्माद्यजुस्तस्मात् दजायत तस्मादस्वा अजायन्दजे केशो भयाद्गतः गावोः जग्निरे तस्माच्चात अजावयः जग्नम्बरे कि प्रोक्षन् वरुकन्दातमग्रतः तेन देवा अयजन्तदाद्य रेखयः सजे पुरुकं यददो कतिदाव्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरोपाद उच्यते ब्राह्मणस्य मुखमासीत् बाहु राजन्याकृता ऊरोदस्य जद्वैश्यः वद्व्याकुशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगोशिष्णो द्यौः समवर्तत उद्भ्याम्बो निर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण अविका देवा जग्नमतन्वत वसन्तोऽस्यासीदजङ्ग्रीक्ष्म इद्मः शरद्धविः सप्तास्यासन् वारिदयत्रे सप्तमिदा कृताः देवा सद्यज्ञान्तान्वान् अवदनान् पुरुषं पशुम् यज्ञेन यज्ञमय जन्ददेवा तानि धर्म निप्रथमान्यासन्न देहनागं महिमानः सचन्दजग्रपूर्वे साध्याः सन्ति देवाः ओमद्भ्यः संवृतः पृथिव्यैरसा स विश्वकर्मणः समवतताग्रे तस्य त्वष्टा विदधद्रोपमेदितं मर्त्यस्य देवत्वमाधानमग्रे वेदाहमेताम्बरुकां महन्तम नित्यवर्णन्दमस परतात् त्वमेव विदित्वादि मृत्युमेति नान्यः बन्धः विद्यते यनाय प्रजापतिचरति गर्भे अन्तर्जायमान बहुधा विजायते तस्य योनिं परिमस्यन्ति धीरा तस्मिन्हतद्दुर्भुवन निविश्वा देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो ध्यातो नमो रुचाय ब्रह्मये ब्राह्मण जनयन्दो देवा
अग्रे तदब्रुवन् तस्मैवं ब्राह्मणो विद्या तस्य देव असानवसे सते लक्ष्मी च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनो व्यातम् ईशाण्डिखाणामुम्ब ईखाण सर्वलोकम्ब ईखाण हिरण्यवर्णामर्णिं सुवर्णा रजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयां गामसवां पुरुषाणः अश्वपूर्वामृतमद्याम् हस्तिनादप्रबोधिनी श्रियं देवीमुपवये श्रीरुमादेवी जुषता तांसोऽस्मिनां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहो पवये श्रिया चन्द्रां प्रभासां यतदा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये आलक्ष्मीरमेणस्यतां कामृणे आदित्यवर्णे तपजोदिदातो वनस्पते तव वृक्षो तबिल्वः तस्य फलानि तपसा रुदन्तो मायान्तरायास्य माया अलक्ष्मीः त्वां देवचकः कीर्तिस्ता मणिना सह प्रादुर्भूतो सुराष्ट्रस्मिन् कीर्तिं वृद्धिं ददातु मे पिपासां बलां ज्येष्ठां लक्ष्मीं नाशयाम्यः अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेषिणे ईश्वरीं सर्वभूतानां तामिहो पवये श्रिया मनस काममाकुतिं वाचा सत्यमसीमहि पशूनां रोगमन्नस्य मयि श्रीश्रयतां यजः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपत्सदन्तसिग्धानि चिक्ली तव समे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां वस्कर्णीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दद्योद्वान् विद्येयं पुरुषाणाम् यस्ति प्रयतो भूत्वा जुह्यादाज्यमन्वः सुक्तां पञ्चदशर्षं च श्रीकामः सततं जपे श्रीकामः सततं जपे श्रीकृष्ण श्री वासुदेवो नरनारायण प्रभु भक्ति धर्मात्मजो जन्म कृष्णो नारायणो हरि हरे कृष्ण घनश्यामो धार्मिको भक्तिनन्दन बृहद्व्रतधर शुद्धो राधा कृष्ण दैवता सरस्वत प्रिय काली भैरवाद्यति भीषण जितेन्द्रियो जितार तीव्र वैराग्य आस्तिका योगेश्वरो योगकला प्रवृत्तिरति धैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्जिता धमानिधि सदुन्निद्र ध्याननिष्ठा तपप्रिया सिद्धेश्वर स्वतन्त्रस्त ब्रह्म विद्या प्रवर्तका पाखण्डोच्छेदन पटो स्वस्वरूपाचलस्थिति
प्रशान्तमूर्ति निर्दोषो सुरगुरुवादी मोहन अति कारुण्य नयन उद्वाद्व प्रवर्तक महाव्रत साधुशील साधु विप्र प्रपूजक अहिंसयज्ञ प्रस्तोत्रा जाकार ब्रह्मवर्णन स्वामी नारायण स्वामी कालदोष निवारक सत्शास्त्र व्यसन सद्य समाधि स्थितिकारक कृष्णाचा स्थापन कर कौलाद्वित कलितारक प्रकाश रूप निर्दम्ब सर्वजीवहिताव भक्ति संबोधको वाग्मी चतुर्वर्ग फलप्रद निर्मत्सर भक्त वर्मा बुद्धि दातादि पावन अबुद्धि ब्रह्म धाम कष्ट पराजित आसमुदनंद सत्कीर्ति श्रीत संस्कृति मोचन उदार सदानंद सद्वे धर्म प्रवर्तक कंदर्प दर्प दल वैष्णव कृतुकारक पंचायतन सन्मान नैष्ठिक व्रत पोषक प्रगल्भो निस्पृह सत्य प्रतिघ्नो भक्तवत्सल अरोधन दीर्घदर्शि षडु निर्विजयक्षम निराहंग विरद्रोह रुजु सर्वोपकारक नियामक स्तुपसम स्थिति विनयवान गुरो अजात वैरे निर्लोभो महापुरुषात्मद अखंडित मर्यादो व्यास सिद्धांत बोधक मनो निग्रह युक्तिघ्नो यमदूत विमोचक पूर्ण काम सत्यवादी सदाचार प्रियदार पुण्य श्रावण कीर्तन सर्व मंगल सद्रूप नाना गुण विचेषित ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय स्वामी नारायण नारायण हरि हरि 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 स्वामी नारायण
સ્વામિનારાયણ ભજવાય. સ્વામિનારાયણ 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 બોલ. સ્વામિનારાયણ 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 બોલ.
સ્વામિનારાયણ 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 બોલ સ્વામિનારાયણ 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 બોલ
નારાયણ નારાયણ હરિ હરિ સ્વામી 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 નારાયણ નારાયણ હરિ
ઘાટીને જાતા વળતા સ્વામી નારાયણ શ્રવણે સાંભળતા સ્વામિનારાયણ શ્રવણે સાંભળતા રે સ્વામિનારાયણ શ્રવણે સાંભળતા રે મારે સ્વામિનારાયણ ભજવાની મારે સ્વામિનારાયણ ભજવાની સ્વામિનારાયણ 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 બોલ સ્વામિનારાયણ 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 બોલ સ્વામિનારાયણ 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 બોલ સ્વામિનારાયણ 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 બોલ મુખે સ્વામિનારાયણ ગાઓ લોક લાજ થકી ન લજાઓ મુખે સ્વામિનારાયણ ગાઓ લોક લાજ થકી ન લજાઓ લોક લાજ થકી ન લજાઓ રે લોક લાજ થકી ન લજાઓ રે મારે સ્વામિનારાયણ ભજવાની મારે સ્વામિનારાયણ ભજવાની સ્વામિનારાયણ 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 બોલ સ્વામિનારાયણ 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 બોલ પ્રેમ સખી કે સ્વામી નિસારો પૂરે બાન કરો શિર મારો પ્રેમ સાખી કે સ્વામી સારું કુરબાન કર્યું શિર મારો પૂરે બાન કરો શિર મારો રે પૂરે બાન કરો શિર મારો રે મારે સ્વામિનારાયણ ભજવાની મારે સ્વામિનારાયણ ભજવાની સ્વામિનારાયણ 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 બોલ સ્વામિનારાયણ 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 બોલ મારે સ્વામિનારાયણ ભજવા રે મારે સ્વામિનારાયણ ભજવા રે મારે हरि ओम सहस्रदेरिका पुरुषः सहस्राक्ष सहस्रपात सभूमिग् सर्वतत्प्रत्वात्यतिदश गुलं पुरुष एवेदग्धो सर्वाञ्जद्भूत यच्च भाव्यम् उदामृतद्वजेरानो यदन्नेनातिरोहते एतावानस्य महिमादो ध्यायास्तपुरुषः पादो त्रिपादोर्ध्व उदेत् पुरुषः पादोषेया भवत् पुनः ततो विक्रमशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः तो अत्यरिच्यदवसाद् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः साम्भृतं मृगदाज्यं पशुस्तां चक्रे वायव्याना
યજ્ઞારણ્ય ગ્રામ્યૌષધે તસ્માદ્યજ્ઞાત સર્વહૂતારે ચાસામાનિ જગ્નિરે છંદાકોશી જગ્નિરે તસ્માદ યજુસ્તસ્માદ જાયત તસ્માદ સ્વા અજાયંદજે કેચો ભયાદતા ભાવોહ જગ્નિરે તસ્માત તસ્માત જાતા અજાભય તન્નગ્નંબરે કે પ્રોક્ષન ભરુગન જાતમગ્રતઃ येन देवा अयजन्त साध्य रेखयस्सजे दत्पुरुकाम्य ददो गतिदाव्य कल्पयन्न मुखङ्गेमस्यासेत् किं बाहु किमोरोपाद उच्यते ब्रह्मणो च मुखमासीत् बाहुराजन्य कृतः तदस्य जदवैषः वद्व्याघ्रसोदरो अजायत चन्द्रमा मनसो दातचक्षुः सूर्यो अजायत श्रोत्रद्वायुस्य प्राणस्य मुखदग्निरजायत नाभ्यासीदन्तरिक्षगौ शेष्णोद्यौः समवर्तत पद्भ्याम्बो मृदिसहस्रोत्रा तथा लोकान् अकल्पयन् जत्पुरुकेण हविका देव जग्नमतन्वत वसन्तोऽस्यासीदाजङ्घ्रिक्म इद्मः सरद्धभिः सप्तास्यासन् वारिदयत्रे सप्तसमिदः कृताः देवाजदिगनन्दनवान अवधनन् पुरुखं पशुं यज्ञेन यज्ञमयदन्न देव तानि धर्माणि प्रथमान्य सन्न देहनागं महिमानः सचन्द यत्र पूर्वे साध्याः सन्ति देवाः अद्यः सम्मृतः पृथिव्यै रसो च विश्वकर्मणः समवर्तताग्रे तस्य द्वष्टाविधद्रूपमेति तन्मर्त्यस्य देवत्वमचानमग्रे वेदाहमेताम्बरुगां महन्दम द्वितीयवर्णन्दमजः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः बन्ध विद्यते यनाय प्रजापति तरति गर्भे अन्तर्जायमानो बहुधाभिजायते तस्य जोनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवन निविश्वाय जो देवेभ्य आदपति जो देवानां पुरोहितः पूर्वोऽधो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तदब्रुवन्न तस्वैवं ब्राह्मणो विद्यातस्य देव असन्वसे सदे लक्ष्मी सपत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनो व्यात्तम् कृष्णण्डिखाणामुम्बै खाण सर्वलोकम्बै खाण हरिः ओं नमस्ते रुद्रमन्यव उतोदयिकवे नमः भाव्यामुतते नमः जय रुद्रशिवा तनूरघोरा पापकाशिनी तया न सन्नवाहन्दमय गिरिशन्दाभिजाकशिमिकं गिरिशन्दास्ते बिभर्गस्तवे शिवाङ्गिरितताङ्कुरुमाहितो शिः पुरुषं जगत् शिवेनवचदात्वा गिरिशाच्च वदामसि यथा नः सर्वमि जगदयक्ष्मग्गो सुमना आद्यभूतदधिभक्ता प्रथमो दैव्योऽपि कथा अहिंसा सर्वाञ्जम्बय सर्वांश जातो धान्यो धराचिः परासु असौ दताम्रो अरुण उत बभ्रोजो मङ्गलः चैनगो रुद्र अभितो दिक्षु श्रिता सहस्रजो वैखागुहेड इमा असौ दो वदर्भदि नीलग्रीवो विलोहितः तैनङ्गो वा अद्रधन् नोदहार्ज
સદ્રઢ મૃડયાતિનઃ નમો નીલગ્રીવાય સહસ્રાક્ષાય મીડુકે અધોતે અસ્ય સર્વાણો હંદેભ્યો કરન્નમ પ્રમંદધન્વનમભયોરાત્યોર્જ્યમ્બા દસ્તે હસ્તૈકવઃ વરાત ભગવો વિજ્યંદનો કપર્દિનો વિશલ્યો બાણવામ ઉત અને સંસસ્ય જાઈકવ આભોરસ્ય શિખંકધિ ગાધે તેર્મે દુષ્ટમ અતે બભૂવતે ધનો ભયયમાન વિશ્વાસસ્વમયજ્ઞય પરિપૂજા હરિતે ધન્વનો હેતિરત્મા વેણુક્તો વિશ્વતઃ ઇખોદિસ્તવારે અસ્મન્મનિધેહિતમ ઓમ શાંતિ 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 સુશાંતિર્ભવતો સર્વારિષ્ટ શાંતિર્ભવતો બોલે હરિ કૃષ્ણ મહારાજ કી જય